मंत्राचल्यः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मत्स्योदराय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वेंकटेशाय नमः वासुदेवाय नमः ब्रजन्नाय नमः बुद्धाय नमः पुरुषोत्तमाय नमः द्वारकिदाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्ण परब्रह्माय नमः उत्तिष्ठन्तबोधिपिशाचाः ये ते बम्बालकाः ये तेषां निरोधेन ब्रह्मा कर्मणमर्वयेत् ओम्भोः ओम्भुवः ओगुंसुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यम् ॐ दच्चवद्रवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अतमा पूज्यतिरसमं ब्रह्मवर्गोऽस्त्रं श्री भगवदाग्नेय भवत्रेतरं सुवयसामने द्वितीय मुहूर्ते श्रीमहाविष्णुराग्नेय रुड्मानस्याद्य ब्रह्मणः द्वितीयवरान्ते श्वेतवराह कल्पे वैवस्वतन्त्रे कलियुगे प्रथमपदे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर् मध्यदेशे अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन श्रीप्लवनामसंवत्सरे उत्तरायणे वसंत ऋतौ ज्येष्ठमासे शुभपक्षे शुभवासरे शवनक्षत्र शुभयोग शुभकर्ण एवं विशेषनिष्ठायामस्यां गोत्रस्य नामस्य गौरवगोत्रस्य भोगे भजङ्गमण्डलमाचरणस्य धाकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौण्डस्य धाकुटुम्बानां चिरकुमारगोत्रस्य महिबाल्यदिनस्य धाकुटुम्बानां ब्रह्मऋषिगोत्रस्य मर्दिक्नन्दस्य धाकुटुम्बानां सांख्यगोत्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य स्रवन्तीनन्दस्य सहस्रनन्दस्य धाकुटुम्बानां सुपर्णसिगोत्रस्य चन्द्रमूर्तिनन्दस्य उत्तराषाढानक्षत्रः वैशालिनन्दस्य अश्विनीनक्षत्रः सह कुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजस्य सीतानन्दस्य ऋत्विकानन्दस्य सायिरक्षितानां सह कुटुम्बानां उपनयनगोत्रस्य अशोकनन्दस्य रूपालीनन्दस्य कौशिकनन्दस्य तोरलनन्दस्य सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साईगणेशनन्दस्य श्रवणीनन्दस्य श्रीहानन्दस्य सह कुटुम्बानां कश्यपगोत्रस्य मुकेश ऐसिंगनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सह कुटुम्बानां दक्षिणमहामुनिगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजानन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सह कुटुम्बानां पैडिपालगोत्रस्य बाबूरानन्दस्य शिवकुमारनन्दस्य कृष्णगिरिनन्दस्य विनय कार्तिकनन्दस्य दीप्ति माधुनन्दस्य केयानन्दस्य रोहितानन्दस्य सह कुटुम्बानां पालकुलगोत्रस्य वेंकटरमणारेड्डिनन्दस्य श्रीदेवीनन्दस्य साईमहाशिवानन्दस्य साईमनोज्रानन्दस्य धाकुटुम्बानां गौरवगोत्रस्य पट्टाभि रामाचरणनन्दस्य भरणीनक्षत्रः माधुनन्दस्य पूर्वाषाढनक्षत्रः सह कुटुम्बानां आत्रेयगोत्रस्य एं वंशनन्दस्य शतविशानक्षत्रः लक्ष्मीदिव्यानस्य भूपानक्षत्रः लक्ष्मीदक्षिणशतविशानक्षत्रः सहकुटुम्बानां जगदाभरणगोत्रस्य वेंकटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनीनन्दस्य धरकुटुम्बानां संदीपनन्दस्य श्रावणीनन्दस्य श्रेयांशनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनन्दस्य पद्मावतीनन्दस्य वसन्तीनन्दस्य बालमहेशं सहकुटुम्बानां पालकुलगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्दस्य ऋषिकरेड्डिनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचरणस्य लक्ष्मीकान्त संतोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य दीक्षितानन्दस्य जयरामनन्दस्य सहकुटुम्बानां सान्द्रशिगोत्रस्य रामदासनन्दस्य रेणुकादेवीनन्दस्य लावण्यनन्दस्य चिरञ्जीविनन्दस्य सहकुटुम्बानां चिरकुमारगोत्रस्य वेणुगोपालरेड्डिनन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डिनन्दस्य हरिवर्धनरेड्डिनन्दस्य सहकुटुम्बानां हरिवर्धनरेड्डिनन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहस्रनन्दस्य लक्ष्मीनारायणस्य सहकुटुम्बानां हेमन्तगोत्रस्य श्रीनिवासनन्दस्य
मंजुलानंद से साई कृष्णानंद से अखिलानंद से धाकुड़मनम कश्यप ऋषभद्र से निखिलानंद से मनोजयानंद से रियानंद से धाकुड़मनम तिम्मेडपुत्र से सरोजिनीबाईनंद से भाग्यानंद से श्रीनिवासानंद से कविता सिद्धार्थन सहस्रानंद से मुख्यमेडपुत्र से सरोजिनीबाईनंद से भाग्यानंद से श्रीनिवासानंद से कविता सिद्धार्थानंद से सहस्रानंद से धाकुड़मनम सोमराज गोत्र से इंदिरानंद से मोहन शिवकुमारन से श्रुतिनंद से अभिषेकनंद से रत्नमन मख्य गोत्र से भानुचंद्र नायडुनंद से अनिता नायडुनंद से रवि आनंद नायडुनंद से अनीशा नायडुनंद से धाकुड़मनम शिवगोत्र से शंकर राजन से शैलानंद से ओंकारानंद से शिवानंद से धाकुड़मनम शिवगोत्र से शंकरानंद से पद्मावतानंद से धाकुड़मनम शिवगोत्र से गंगाधरनंद से माधवेनंद से साई श्रेयानंद से धाकुड़मनम छंदगुड़ गोत्र से संतोष कुमार नंद से रजितानंद से वेंकटम्मानंद से धाकुड़मनम भारतुल सुभद्र से प्रभादेवनंद से सांबशिव दीपानंद से शैलजन श्रुतिनंद राजेनंद धाकुड़मनम जिलगढ़ गोत्र से पवन कुमार नंद से पद्मावती किरणनंद से धानुनंद धाकुड़मनम बारकुल गोत्र से प्रदीप पलिनंद से करुणानंद से कर्णिकानंद से धाकुड़मनम वेन्नुल गोत्र से वेंकट सुब्बारेड्डी से संजीव कुमार नंद से बाल पंडारेड्डी से अक्षतरं सुवर्णं समेतरं चरितरं धाकुड़मनम मार्कंडेय ऋषिगोत्र से राममोहन से रेणुकानंद से साई कृष्णानंद से प्रीतिनंद से धाकुड़मनम शिवरी गोत्र से महेशं से विजयलक्ष्मीनंद से विनय कुमार विशन तन्विशन धाकुड़मनम यादव गोत्र से मोहन रेड्डीनंद से मोहन रेड्डीनंद से वालीनंद ऋषिकेश रेड्डीनंद धाकुड़मनम बीदर गोत्र से राकेश नंद से धाकुड़मनम शिवरी गोत्र से महेश नंद से विजयलक्ष्मीनंद से विनय कुमार विजय तन्विशन धाकुड़मनम यादव गोत्र से मोहन रेड्डीनंद से वालीनंद ऋषिकेश रेड्डीनंद धाकुड़मनम बीदर गोत्र से राकेश नंद धाकुड़मनम राकेश नंद से धाकुड़मनम शंकर गोत्र से नरेश नंद से नागरानंद से मनीष नंद से अतिनंद से मंगलनंद मनमानंद धाकुड़मनम गोत्र से विकासानंद से पावनीनंद से लक्ष्मीनंद से वैभवानंद धाकुड़मनम सूर्यगढ़ गोत्र से सूर्यगढ़ गोत्र से राजेंद्रनंद सूर्यकांत शिवराम कृष्ण प्रसन्न से बालाजी प्रसन्न से कलावेतनंद धाकुड़मनम
वसिष्ठगोत्रस्य वेङ्कटसोमराजस्य शिल्पांश धियां अर्जुनांश आकुटुम्बानां निरुडगोत्रस्य रवीन्द्रनाथरेड्डिनंदिस्य आयुष्यम् आरोग्यं श्रियं बलं तेजः देहि मे अव्यवाहन श्रियं देहि मे अव्यवाहन ओम नमो ईशे नमस्कारं कश्यपऋषिगोत्रस्य सनन्दनंश अलोचनांश अभिषेकांश आकुटुम्बानां సరే బట్ పెద్ద శివుడి దగ్గర నుంచి ఒక కొత్త చెక్క యాపి वृषट्लगोत्रस्य विकासनाम्नस्य पवनिनंच लक्ष्मीजनंच वैवानंच हयकुटुम्बंच रेकुटगोत्रस्य राजेन्द्रनंच विवेकानंच शिवरामकृष्णप्रसन्नंच बालाजीप्रसन्नंच कलावतीनंच हयकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मणंच वाणीसुजनंच लक्ष्मीसुतयानंच हयकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजस्य शिल्पानन्दस्य धियानन्दस्य अर्जुननन्दस्य हयकुटुम्बानां निरुडगोत्रस्य रवीन्द्रनाथरेड्डिनंच सुभाषनंच निहारकरेड्डिनंच कार्तिकरेड्डिनंच रामसुब्बारेड्डिनंच नागलक्ष्मणंच हयकुटुम्बानां రోడ్ ఇప్పుడు వస్తావా नागलक्ष्मणंच हयकुटुम्बानां पण्डलगोत्रस्य श्रीनिवासरेड्डिनंच स्वाधीनंस्य आशिषरेड्डिनंच रेचलारेड्डिनंच नितीशरेड्डिनंच हयकुटुम्बानां कौण्डलगोत्रस्य श्रीशैलनंच सरितानंच सूर्यनंच हयकुटुम्बानां कश्यपऋषिगोत्रस्य अभिषेकांश हयकुटुम्बानां कश्यपऋषिगोत्रस्य प्रवीणकुमारनंच मानसरत्नंच मानसिनंच हयकुटुम्बानां पुष्पगोत्रस्य धनञ्जयनंच विजयलक्ष्मणंच शरण्यनंच कलावतीनंच हयकुटुम्बानां नविशगोत्रस्य रविकुमारनंच सुधा पूर्णिमानंच रोषितासं धर्मश्रं गुरुमानंच हयकुटुम्बानां पशुपालगोत्रस्य वेङ्कटधर्मनंच रजनीकृष्णंच हयकुटुम्बानां हयकुटुम्बानां वृष्टिगोत्रस्य अजयकान् संगीत अंकितं कृतिकान् सर्वकान् हयकुटुम्बानां कश्यपगोत्रस्य लक्ष्मीकुमारेण सतीशं दुर्गाललितानंच हयकुटुम्बानां चरणगोत्रस्य नरसिंहरेड्डिनंच कल्पनारेड्डिनंच महेशरेड्डिनंच कृष्णारेड्डिनंच प्रमीलारेड्डिनंच हयकुटुम्बानां वृषलगोत्रस्य अभिषेकनंच रेणुकानन्दस्य अजयत्रीनंच रयांशंच हयकुटुम्बानां पाण्डवलगोत्रस्य दशरथनंच चन्द्रकलानन्दस्य राजेष्टनंच अर्चनानन्दस्य हीतिकायशनंच महितानंच हयकुटुम्बानां ताबेलगोत्रस्य वेङ्कटरमणानन्दस्य यामिनीसिंहनंच लोकेश्वरीमहन्नं जयेश्वरपरमहन्नं हयकुटुम्बानां भारद्वाजगोत्रस्य तत्वशानन्दस्य मानन्दस्य विनायकानन्दस्य सहकुटुम्बानां कुर्मिलगोत्रस्य परशुरामरेड्डिनंस्य सङ्गीतानन्दस्य सञ्जनानन्दस्य सृजनानन्दं सहकुटुम्बानां शिवगोत्रस्य दयानन्दंस्य सुजातानन्दस्य शालिनंस्य गीतानन्दस्य विघ्नेश्वरं सहकुटुम्बानां मर्षट्लगोत्रस्य प्रवीणकुमारनन्दस्य राणी दुर्गादेवीनन्दस्य कीर्तन वेङ्कटरामसायनन्दस्य कीर्तिनन्दस्य सहकुटुम्बानां इन्कुलगोत्रस्य श्रीनिवासनन्दस्य श्रीजानन्दस्य वरुणतेनन्दस्य సరే पशुपनेड गोत्रस्य अशोक कुमार नामस्य शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य धियानन्दस्य स्निग्धानन्दस्य कुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनन्दस्य मञ्जुरानन्दस्य नीरदानन्दस्य तेजस्विनन्दस्य मेधस्विनन्दस्य देवांशस्य कुटुम्बानां वडगऋषिगोत्रस्य सत्यवतीदेवनन्दस्य फणिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य सहकुटुम्बानां
ध्यानगोत्रस्य सीतारामायणं च माधुर्यं च नागदेव चैतन्यानं सह कुटुम्बानां चट्टिबालगोत्रस्य वेङ्कटनागश्रेष्ठं च प्रभादेवीनं च सायश्यामनं च लक्ष्मीलास्यानं सह कुटुम्बानां पैडिपालगोत्रस्य मणिकण्ठनं च साहित्यजनं च आदित्यनं सह कुटुम्बानां हामर्लगोत्रस्य रमणं च लक्ष्मीनं सह कुटुम्बानां उपवनस्य गोत्रस्य वंशी कृष्णनं च हिमजनं सह कुटुम्बानां मुरकलगोत्रस्य कृष्णनं च रजनीकुमारनं च साई कुमारनं च साई वैष्णव सुब्रह्मण्यं च राजलक्ष्मणं सह कुटुम्बानां जमदग्निगोत्रस्य शङ्करनं च शोभा राणीनं च शिवकुमारनं च राधिकानं च गायत्रीनं च महेशनं प्रियानं सह कुटुम्बानां माधवगोत्रस्य भालकर्णं च लक्ष्मणं च निरञ्जनं च कृष्णनं सह कुटुम्बानां कालकुलगोत्रस्य कृष्णेन निधनं च उमानं च साई कृतं निधनं सह कुटुम्बानां वीरकुणालगोत्रस्य शरच्चन्द्रनिधनं च सुप्रियं च भगवान् निधनं च शोभानं सह कुटुम्बानां मृदुनालगोत्रस्य हर्षवर्धनिधनं च मनीषानं च नित्यमनिधनं च हिमवन्तनं सह कुटुम्बानां मुदनकुलगोत्रस्य वरप्रसादनं च नागरानं च विकासं च विनयनं सह कुटुम्बानां मूलकुलगोत्रस्य नवीनकुमारनं च विकितानं सह कुटुम्बानां चन्द्रपालगोत्रस्य चंद्रपालगोत्रस्य हरिप्रसादेन ज्योतिरंजन जितेन्द्रप्रसादेन च विनीतप्रसादेन च सह कुटुम्बानां नागोलगोत्रस्य भानुमूर्तिनं च श्रवणनक्षत्रः पुष्पलतानस्थानक्षत्रः रविकुमारनं च स्वातिनक्षत्रः सह कुटुम्बानां नागेश्वरगोत्रस्य मोहनदानं च नन्दनं च सायकृति कृतिकानं च सायकृतिकानं हस्तानक्षत्रः सह कुटुम्बानां महिपालगोत्रस्य वेङ्कटरामयनं च ज्येष्ठनक्षत्रः कल्याणनं च पुनर्वसुनक्षत्रः सह कुटुम्बानां नागेश्वरगोत्रस्य हर्षनं च कृतिकानक्षत्रः तेजस्विनं च ज्येष्ठनक्षत्रः मायनं च हस्तनक्षत्रः सह कुटुम्बानां गोत्रस्य साईनाथनं च माधवीनं च साई सोनालीनं च साई श्रेयानं सह कुटुम्बानां भारद्वाजगोत्रस्य रतन भारद्वाजन संजयनं ऐश्वर्यं हर्षितानं कार्तिकेयराजनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौनं च राणीनं च अरुणकुमारनं च निकितानं च हर्षवर्धनं सह कुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहगौनं च माधवनं च आश्रयानं च क्रियांशं सह कुटुम्बानां विष्णुगोत्रस्य विदुरराजनं च ज्योतिरिनं पुष्पनं सह कुटुम्बानां मारुट्यगोत्रस्य वेङ्कटसत्यनारायणं च श्रीलतानं च जयसाई देवकं जयसाई देविकानं सह कुटुम्बानां मारुट्यगोत्रस्य वेङ्कटसत्यनारायणं च
వెంకట సత్యనారాయణం చ శ్రీలతం చ దేశ దీపికానం సాయకుడుమానం పరశురామ గోత్రస్య జయకుమారం చ మృగశిరా నక్షత్ర రసజం చ విశాఖా నక్షత్ర ఆరుద్రాణం చ జ్యేష్ఠ నక్షత్రం చ మఖా నక్షత్ర సహకుడుమానం కౌండేన గోత్రస్య వసువర్ణం చ కావ్యానం చ ప్రణవీనాం చ యశస్వినం సహకుడుమానం ఆరుద్ర గోత్రస్య హనుమంతరం చ లక్ష్మణం చ భారతానం చ స్వాధీనం చ లక్ష్మణం చ ఆదిత్యనం సహకుడుమానం చెరుకునోదగోత్రస్య వెంకటరెడ్డినం చ వరదనం చ వినయరెడ్డినం చ వికాసనం సహకుడుమానం పురంగోత్రస్య కోటేశ్వరం చ శేషకుమారం చ వెంకటేశ్వరం పైకిన గోత్రస్య సంతోష్ కుమారం చ జాన్వినం చ సంపత్కుమారం చ ప్రియాంకనం చ బేబీనం చ నక్షత్ర సారాభాయనం సహకుడుమానం గార్గే గోత్ర సంజయనం చ రవీనం చ భాస్కరం సహకుడుమానం పెండికుల గోత్రస్య అనంతం చ ప్రియాంకనం సహకుడుమానం మీనకుల గోత్రస్య రాములం చ రమణం సహకుడుమానం గోత్ర గోత్రస్య శేష గీతం గీతం చ రామకరం సహకుడుమానం గోత్రస్య సందీప్ బలినం సోనియాపడం మంజరీపడం స్నేహితు బలినం సహకుడుమానం గౌతమ గోత్రస్య నందరామం చ ఎంట్రన్స్ దేవినం సాయాయితం చ లక్ష్మీ లక్ష్యానం సహకుడుమానం మిత్రుల గోత్రస్య ఈశ్వరుడు శత్రుఘ్నం నీతికుమారణం చ నిజస్వనం సహకుడుమానం కొండేని గోత్రస్య పారిజాతనం చ వెంకటేశ్వరం చ మంజుళనం చ లక్ష్మీ ప్రసన్నం సహకుడుమానం పైడిపాల గోత్రస్య జ్ఞాతయానం స్వప్నం శ్రీహితనం శ్రీకుందం సహకుడుమానం కొండేని గోత్రస్య పారిజాతనం చ వెంకటేశ్వరం చ మంజుళనం చ లక్ష్మీ ప్రసన్నం సహకుడుమానం नागेन्द्रं शिवप्रसाद रंजित कुमार रंजसा मनीषानंदस्य रेणुकानं च वीरनं च ध्रुवं च गौतमनं सहकुटुम्बनामन गोत्रस्य वंशी कृष्णनं च मलयनं च नागमनं सहकुटुम्बनं प्रसन्नं गोत्रस्य सुब्बानं च वेंकटरमणं च शिवप्रसादं स्वातनं सौरज यदां सुधा रानीनं च श्रीवैष्णवं सहकुटुम्बनामन
वर्लगोत्रस्य किशनवर्णस्य सुधीरकुमारस्य कुटुम्बनं विपुलगोत्रस्य नागवेन्द्र सन्दीपनस्य मौनिकानन्दस्य ज्ञान ज्योतिर्नामनस्य वेङ्कटरमस्य श्यामनस्य कुटुम्बं नागेन्द्र महर्षिगोत्रस्य नन्दिकुमारनस्य मनीषानस्य रेणुकानस्य धीर्नस्य ध्रुवनस्य गौतमनस्य कुटुम्बं रामणगोत्रस्य वंशीकृष्णनस्य मल्लेनस्य नागमनस्य कुटुम्बं पशुवनेलगोत्रस्य सुब्बरनस्य वेङ्कटरमणस्य शिवकृष्ण स्वातिनन्दस्य सौरतेजनन्दस्य सुधा राणीनंच श्री वैष्णव सहकुटुंबान रावणगोत्रस्य वंशीकृष्णस्य मलयनस्य नागमनस्य सहकुटुम्बानां पशुवनेलगोत्रस्य सुब्बर्णस्य वेङ्कटरमणस्य शिवप्रसाद स्वातिनस्य सौरदेवसुधान श्रीवैष्णव सहकुटुम्बानां योगाम्बानन्दस्य सहकुटुम्बानाम् अनन्तरशिवतरस्य रत्नान्दस्य रोहिणीन सहकुटुम्बानां श्रीवत्रगोत्रस्य जगन्मोहनस्य सहकुटुम्बानां भावनस्य साईमानसनन्दस्य भारतीनस्य सहकुटुम्बानां नायकगोत्रस्य जन्म चन्द्रशेखरनन्दस्य शैलजानन्दस्य शशाङ्कनन्दस्य हिमशैलनन्दस्य श्रीहानन्दस्य श्री आर्नानन्दस्य सहकुटुम्बानां बसवलगोत्रस्य ज्योतिरामलक्ष्मणन्दस्य अभिषेकनन्दस्य आश्रितनन्दस्य सहकुटुम्बानां श्री भगवदाज्ञावोत्रसंज्ञानस्य देवी पोषणदेवता ध्यानंतरमंगल मांगल्य शिव सर्वासाधिके शरण्यात्र्यंबके देवी नारायणमस्तुं हेमासनः ध्यायामि ध्यानसतीयम् आवाहयामि सिंहासनार्थं नक्षत्रं नमस्यामि पादयोः पाद्यं नमस्यामि हस्तयोः अर्घ्यं नमस्यामि शुद्ध आसनं समर्पयामि शुद्ध आसनं समर्पयामि देवमात्रम् अत्रेज्ञातं पुष्पाणि समर्पयामि देवमात्रं यज्ञोपेतार्थं बलं गृह्णार्थं पुष्पाणि समर्पयामि देवमात्रनानाविध परिमलपत्रपुष्पपूजां करिष्ये ओम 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 प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः सुरभ्यै नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः शुचये नमः स्वाहाय नमः स्वदाय नमः च्युताय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्म्यै नमः नित्यपुष्टाय नमः विभावर्त्यै नमः आदित्याय नमः दित्याय नमः दीप्त्याय नमः वसुदाय नमः वसुदाय नमः कमलाय नमः कान्ताय नमः कामाक्षाय नमः क्रोध संभवाय नमः उग्रप्रदाय नमः बुद्धये नमः अनगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्ताय नमः तुष्टाय नमः दारिद्र्यनाशिन्ये नमः
ऋतुपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः बिल्वनिलये नमः वरारोहिण्ये वसुन्धराय नमः सुधाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनधान्यगत्ये नमः सिद्धे नमः श्रीणसौम्ये नमः दुपवेशमतारण्यामरलक्ष्मी वसत्प्रदाय नमः हिरण्यप्राकाराय नमः समुद्रधन्याय नमः धियाय नमः मंगलादेव्यै नमः विष्णुवाक्यस्थलस्थिताय नमः नारायणसमाश्रिताय नमः दारिद्र्यरञ्जन्याय नमः सर्वोपद्रववारिण्याय नमः नवदुर्गाय नमः महाकाल्याय नमः ब्रह्मा विष्णुदेवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्याय नमः ग्रापयामि साक्षात् दीपं दर्शयामि नैवेद्यम् ओं भूर्भुवस्वः प्रचोदयात् सत्यं वर्तेन परिचिन्तनमस्तमग्रपश्चरणमस्य वजस्करमं कर्पूर नीराजनम नीराजनं दर्शयामि नीराजनानन्तरं तत्र आचमने समर्पयामि मन्त्रपुष्पं राजाय दाहने नमः वयं वै श्रवणाय कुर्महे समयं कामाय कामेश्वर वै श्रवणदत्तः कुबेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्मां तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुराणमन्तश्चरति भूतेषु गुहायां स्मृतिषु ओं यज्ञस्त्वं महत्कर्षं रुद्रस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः ओं तताप आबोध्यो वीरसमृतं ब्रह्मा पूर्वोऽसुरं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणं ब्रह्मा शिवो मे अस्तु सदा शिवों वेदोक्त सुवर्ण दिव्य मंत्रपुष्पं समर्पयामि ओं प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजां समर्पयामि मंत्रहीनं क्रियाहीनं मध्यहीनं परमेश्वरी यत्पूजितं मया देवा परिपूर्णं तदस्मिन् द्यावाहनं षोडशोपचार पूजां समर्पयामि